मोक्षः तत्र आगन्तुकः मा भूत् इति कृत्वा तस्मै साधकाय साधयति इति साधकाय नाम नित्यसिद्धोऽपि तत्र आत्मनः यत् परिच्छिन्नत्वं किञ्चित् कत्व कदाचित् कत्व संकोचादि विभ्रमः यत् भवति तदपाकरणं भवति। मोक्षः नाम किमपि साधनीयं नास्ति। तत्र तस्मै साधकाय साधयति इति मोक्षालयम्। अत्र प्रसङ्गवशात् मोक्षालयं मोक्षस्य आलयः आश्रयः अर्थात् मुक्तानाम् अपि मोक्षस्य एव कामस्य अर्थस्य धर्मस्य मोक्षस्य आलयं परमं ध्रुवं किं भवति कामकलात्मकं कामकला कामकलायाः महत्त्वम् एवं कामकलारूपम् अक्षरं यत् समुत्थितं समुद्भवः उदगच्छति स्वतः स्वरसतोऽपि सर्वेषां प्राणिनां हृदये कामकला अनाहतनादात्मना नदति। अनेन धर्मार्थकाममोक्षाणाम् आलयं परमं ध्रुवं नाम अत्र प्रारम्भे प्रणवास्पदः प्रणयिता नीत्वोच्चरन्ति स्फुटम् इति अपि तत्र लिखितं शास्त्रान्तरे। कामकलायाः ध्यानं अच्छा इदानीमर्थरत्नावली दिशा कामकलायाः विवेचनं भवति। तस्य तदपेक्षा युक्तस्य तद्विघ्नरूपतया कालाग्न्यादिशिवाङ्कतत्त्वभूमिषु यो महाभोगः स एव अस्य विषम् उच्यते। कालाग्न्यादिशिवान्ततत्त्वभूमिषु एकस्यामपि तत्त्वभूमिषु अवच्छिन्नः यदि स्यात् तो तत्तत् ग्राह्यग्राहकतारतम्येन संकोचः भविष्यति। संकोच एव विषम्। विषनाम मृत्युः। यो वै भूमा तत्सुखं यदल्पं तन्मर्त्यम्। तो अत्र मर्त्यत्वात् तद् हेतुत्वात् विषं कालाग्न्यादि शिवान्त तत्त्वभूमिषु यः संकोचः तद्भवति तत्त्वभूमिषु यो महाभोगः आहत्य यः महाभोगः तद्भवति विघ्नरूपेणागतं विषरूपं तदपि साधकाय प्रयच्छति इति विशालयम् उच्यते। अथवा अर्थान्तरूहे विषम जलम विषम अमृतम इति विषशब्दस्य अमृतपर्यायत्वम् अस्ति। यत् तर्हि एव प्रोक्तम् औषधं विषम औषधम्। तो एतत् सर्वं कामकलायाः शरीरे कामकलायाः भावना क्रियते। तदेव तत्त्वप्रवरं निजदेहं विचिन्तयेत् स्वशरीरं तत्त्वप्रवरम् अर्थात् तत्त्वेन अधिष्ठितम् इति स्वशरीरे भावयेत्। क्यों जी भोवी जी स्पष्टं भवति न वा? जी प्रणम्यन्ते स्वामीचरण। प्रणम्यन्ते स्वामीचरण। परमामृतसमुद्रे प्रकाशानन्दसामरस्य लोलीभूते एनं साधकं प्लावयति इति यावत्। तो हम विषममृतं परमानन्दसमुद्रे अमृतालयम् अमृतस्य आलयम् अमृतवापिका विमर्शवापिका और आनन्दवापिका तत्र आनन्दवापिका वापिकाः सन्ति अस्य चिन्तामणिमयगृहराजस्य अभ्यन्तरे वापिकाः भवन्ति। आनन्दवापिका विमर्शवापिका तत्र वापिकासु साधकं न निमज्जयति किन्तु ततः तस्योपरि प्लावयति। अर्थात् कामेषु मोक्षस्य अपि आत्यन्तिकपुरुषार्थत्वम् एव भवति किन्तु नित्यशुद्धसिद्धमुक्तिपक्षे मोक्षस्य अपि तत्र साध्यत्वं न भवति। साध्यसाधनदोषः मोक्षे आयाति। सिद्धसाधनदोषः नित्यसिद्धस्य आत्मनः स्वप्रकाशात्मनः परमेश्वरस्य नित्यशुद्ध स्वभावत्वात् तस्य च प्रकाशात्मनः तत्र तस्मिन् अन्येषाम् आगन्तुकत्वात् अन्येषां यत्किमपि धर्मार्थकाममोक्षाणां तस्मिन् पर्यवसेयत्वात् तत्र कालमोक्षालयं विषमोक्षालयं तत् किञ्चित् पाठभेदे तत्र विच्छेदभेदे विषमोक्षालयं किम् उक्तमासीत् विषमोक्षालयं
मूले आसीत् धर्मार्थकाममोक्षाणाम् आलयं परमं ध्रुवम्। धर्मार्थकाममोक्षाणां धर्मार्थकामविषयाणाम् आलयम् इति विषमोक्षाणाम् आलयम्। कामादिविषमोक्षाणाम् आलयम् इति तदिदम् अक्षरम् उद्धृतम् अभ्यस्तं कामकलाक्षरं कामालयम्। तो कामकलायाः असति एको धर्मस्य जिज्ञासा न भविष्यति, बुभुक्षा न तत्र बुभुत्सा न भविष्यति, और किं भवति, मुमुक्षा न भविष्यति। और ये चिकीर्षा यज्ञादिषु तद् किमपि इच्छाशक्त्याः इच्छाशक्तेः तत्र अनुगमं विना कस्मिंश्चित् अपि कर्मणि प्रेरकत्वं न भविष्यति। अतैव कामकलायाः अतीव महात्म्यं तान्त्रिकेषु बहुमाहात्म्यं वर्तते। शुभेच्छा इच्छायाः सती एव शुभेच्छा और अशुभेच्छा वा भवति। यस्य इच्छा एव नास्ति निरीहस्य तस्य न तु शुभेच्छा भवति न तु अशुभेच्छा भवति। अतएव कामकलायाः सती एव आदिर्वाग्भवम् कामादि विषमोक्षाणां पाठः एक अपरा पाठः धर्मार्थ काममोक्षाणाम् आलयः इति पाठस्तु स्पष्टम्। तो पुरुषार्थ चतुष्टयस्य स्थानं न तु विद्या जप चक्र राजादीनि, तत्र कामकलायाः विद्या जप चक्र राजादिभ्योऽपि उत्कृष्टतरत्वम् अत्र साधितम्। विषमोक्षः शक्तिबीजम्। विषम विषम तत्र अत्र शक्तिबीजस्य त्रिशूलबीजस्य शान्ति विषाणां प्रशमकरत्वम् अपि स्वीक्रियते। सकार औकार विसर्ग विसर्गोपेतान पेतस्य अस्य बीजाक्षरस्य अपि बीज एवं शक्तिबीजाक्षरत्वं मन्यते। तो तस्य विषमोक्षणम् अर्थात मृत्युजित मंत्रस्य अवयवत्वेन यद्वा स्वातन्त्र्येण अपि यत् प्रोक्तं चन्द्रमण्डले चन्द्रमण्डले ध्यात्वा पौर्णमास्यां चन्द्रबिम्बे ध्यात्वा श्री ललिताम्बिकाम् एक ललिता सहस्रनाम्नां फलश्रुत्यां वर्तते। तो अस्य आयुष्करं योगः वर्तते। तेन सर्वेपि विषाणां मोक्षः भवति, प्रशमनं भवति। अत एव कामकलायाः यद्वा बाडवबीजस्य तृतीयबीजस्य तार्तीयबीजस्य विषममोक्षणं विषमोक्षालयम् अर्थात विषमोक्षः येन भवति बीजामृतेन तस्य आलयः ये सर्वं आत्मानं कामकलात्मकं ध्यायन् पराबीजं हृदयत्वेन ध्यायन् कृतकृत्योऽहम् इति मत्वा यथा सुखं विहरेत एवं पद्धत्यादिषु लिखितं वर्तते। तो तृतीयं बीजं भवति आलयः, द्वितीयं कामकला भवति आलयः, और तस्मिन् निहितं भवति किं प्रासादमन्त्रम्। एवमुपि अस्य अर्थः सम्यक् लगति। विषशब्दो अमृतपरः। अपरा एका अर्थान्तर ऊहे विषशब्दः अमृतपरः भवति। विषः नाम अमृतम्। औषधं विषमौषधम् इति उक्त्या अस्मिन् एकः विषशब्दः विषपरः भवति, गरलपरः, अपरः भवति अमृतपरः। विषजलामृतपदानां पर्यायत्वात् तच्च मोक्षस्य विशेषणम् इति प्राज्ञो व्याचक्षते। विषशब्दः अमृतः और तस्य अमृतत्वं नाम अमृतत्वस्य अमृतत्वं भवति, अमृतत्वम् एव मोक्षः। मरणधर्मा देहादिभ्यः विलक्षणः स्वात्मानं सप्रकाशात्मनः सप्रकाशात्मशिवत्वेन अभ्युपगम एव मोक्षः। आदिर्वाग्भवकूटं विषमोक्षः शक्तिकूटम्। तो एवमपि अस्य अर्थः कैश्चित् टिप्पण्यां लिखितम्। अर्थरत्नावली कारमतं तु एवं न प्रतीयते, तथापि टिप्पण्यां केनचित् स्वपार्श्वात् उपन्यस्तं। तथापि अर्थगृभीता उक्तिः कार्यात्मकं कारणयोरभेदेन चिन्तयेत् इति। स्वशरीरम् अत्र तत्त्वप्रवरं निजदेहं विचिन्तयेत् वामकेश्वरदर्शने तदेव कामकलाक्षररूपम् एव तत्त्वप्रवरम् अवश्यमेव ज्ञातव्यतया अपगन्तव्यम्। तत्त्वप्रवरं भवति
यदा पृथिव्यादि और शिवान्तम अनुत्तर पर्यन्तान षट्त्रिंशत् तत्त्वान् व्याप्नोति कामकला। कामकलायाः पृथिव्यादि शिवान्ततत्त्वेषु यथा सूत्रे मणिगणा इव गीतासु भगवता प्रोक्तं मयि सर्वमिदं प्रोक्तं प्रोतं न तु प्रोक्तं प्रोतं सूत्रे मणिगणा इव मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। इदम् इत्यनेन षट्त्रिंशत् तत्त्वानाम् एव ग्रहणं क्रियते आगमिकैः। तो अतएव सर्वं सूत्रे मणिगणा इव सर्वं मयि एव मयि कामकलात्मनि मयि कामकलात्मके अक्षर रूपे मयि एव सर्वं प्रोतम् अतएव तत्त्वप्रवरत्वम् ज्ञातव्यतया अवगन्तव्यं तत्किं कामः पंचकारण रूप परबिंदु स्वभावः। पंचबिंदवः कामकलायाः लेखने ईंकारः भवति। आदौ एक एव तत्र मया कदाचित् लिखितं प्रदर्शितम् अपि। शारदालिप्यक्षरे एकं ऋजु रेखा दत्वा तस्य उपरि बिन्दुत्रयं भवति ईम्। एक लेखां कृत्वा हकारार्धं लिखित्वा भवति ईकारः। तस्य उपरि बिन्दुद्वयं द्वयं दत्वा ईकारः तस्य उपरि अपरम् अपि बिन्दुं दत्वा भवति ईंकारः। तो तत्र पंचबिंदु 1 2 3 4 और 5 शिव एव परमानंद लक्षणो नान्यः स कामः कमनीयत्वात्। तत्र कामः निरतिशयवरेण्यत्वात् कामः लिखितं पंचदशीकारमतेऽपि यः आत्मव्यतिरिक्तम् आत्मनस्तु कामाय सर्वं प्रियं भवति। आत्मनस्तु काम न हि सर्वस्य कामाय सर्वं प्रियं भवति आत्मनस्तु कामाय सर्वं प्रियं भवति। आत्मनस्तु कामाय सर्वं प्रियं भवति। तत्र आत्मनस्तु कामाय सर्वं प्रियं भवति इत्युक्ते परमानन्दस्य आत्मनः निर्दिशयवर्णीयत्वात् कमनीयत्वात् स एव शिवः परमानन्दलक्षणः शिवः। कमनीयता लावण्यं भद्रता लोकरूढ्या तु कमनीयं वसौ काचित् महिला अतीव कमनीया कमनीयवर्णं यद्वा अतीव कमनीयः यत् काम्यते सर्वेभ्यः काम्यते सर्वेभ्यः तस्य नाम भवति कमनीयता। तो लावण्यं भद्रता अस्य नाम कमनीयता भवति। किन्तु परमार्थदिशा कामः कमनीयत्वात् निर्तिशयवरेण्यत्वात् परमेश्वर एव कामः परमानन्दलक्षणः शिव एव कामः। सो कामयत् ये प्रथमः शिक्षोन्मेषः भवति ज्ञानेच्छा क्रियात्मकः स्वातंत्र्य शक्ति शबलः परमेश्वरः यदानीं स्वस्मिन् क्षोभम् उत्पादयति शिक्षोन्मेषः यदानीं प्रथमः भवति स एव कामकला सा एव कामकला सा शिक्षोन्मेषः इदानीमपि संपूर्णं सृष्टिजातं व्याप्नोति। किंतु क्वचित् कदाचित् साधकेभ्यः यथा द्रुतपाठे चरमधातु विसर्गे और अतिकृष्टः अतिक्रुद्धः प्रहृष्टो वा किं करोमि इति वा मृशन् इत्यादि दशासु अति दरदर्शने तत्र ज्ञानेच्छा क्रियाणाम् ऐकलौल्यं भवति। तत्र ऐकलौल्ये सति सा प्रथमा इच्छाया प्रथमा त्रुटिः। तो सा कामकला संपूर्णं विश्वं व्याप्नोति। केवलं ये आगमशास्त्रे दीक्षिताः तेभ्यः एव स्वात्माभेदेन स्वाभ्यन्तरे अनुसन्धातुं शक्यते। तो तस्य एव अत्र प्रसङ्गः वर्तते और तेन उपलक्षितं परमसुखम् एव कमनीयं नान्यस्य तदस्ति अनित्यतादि दोषदुष्टत्वात्। तो द्वितीयम् एकस्तु स्वतः एक भवति परमानन्दलक्षणः शिव एव अन्यः नास्ति तत्र सद्वितीयत्वात्। तृतीये परमसुखत्वं भवति परमेश्वरस्य परमशिवस्य एव भवति। तत्र अधस्तनीयेषु सदाशिव ईश्वर शुद्धिविद्या और मया अधस्तनीयेषु शून्यप्रमात्रीणां तो केवलं सुखाभासमात्रम् एव भवति। तत्र शुद्धविद्यादिदशानां किं भवति शुद्धविद्यादिदशायां भवति
तत्र सातिशयत्वं किञ्चित्कत्वं कादाचित्कत्वं। तो सातिशयत्वं कस्यचित् अधिकं भवति, कस्यचित् न्यूनं भवति, कस्यचित् कदाचित् भवति, कदाचित् न भवति, सावधिकं भवति। तो एवं सति परमसुखं तु केवलं परमेश्वरस्य, ये परमशिवस्यैव भवति, अन्यस्य कस्यापि नास्ति। तत्र कथम् अनित्यतादिदोष, अनित्यता एव कादाचित्कत्वं, किञ्चित्कत्वं, सातिशयत्वम्। एभ्यः एभ्यः अस्पृष्टः अपरामृष्टम् आनन्दं भवति परमेश्वरस्य, एभ्यः संकुचितम् आनन्दः भवति शिवव्यतिरिक्तानाम्। अत एव प्रोक्तं शिव एव परमानन्दो लक्षणः कामः। कामरूपो ह्ययं देवी अनङ्गो रूपवर्जिता, क्षोभयामि प्रजा सर्वा नित्यं वै क्लेदयामि च। अत्र कामस्य अनङ्गस्य अत्र अनङ्गरूपः देव्या एकस्मिन् तन्त्रे एवं लिखितं, किन्तु तत्र कामरूपो हि अयं देवी अनङ्गो रूपवर्जिताः। तो अस्य मन्ये कश्चित् ब्राह्मणारण्यकग्रन्थेषु एवं लिखितं। कामः स्वो अनङ्गुलिरावयत् सो जिह्वः अचश्चत। एवं अनङ्गः रूपवर्जितः कामः अहमेव। तत्र कामस्य अपि भगवतः सायुज्यत्वं मन्यते। भगवत्सायुज्यं कामः प्राप्तः तेनैव भगवतः स्वयं कामरूपत्वम् और कामस्य च भगवतरूपत्वम् इति सिद्ध्यति। तर्हि एव कामराज इत्यस्य विद्यायां कामराज एव ऋषिर्भवति, मन्मथ एव ऋषिर्भवति। तथा तस्यैव निर्विशेष सुखस्य सामरस्य स्वभावत्वात् इतर कामवत् कामत्वम् उच्यते। तो अबरः अस्य यदु हि शिवयोः अविनाभावपक्षे शिवस्यैव सर्वेभ्यः निरतिशयकमनीयत्वात् काम्यत्वात् शिव एव कामः सो कामयत् इति पक्षे इच्छाशक्ति स्वातंत्र्यशक्ति सबलितः शिवः शिवशक्ति सामरस्य स्वभावत्वात् इतर कामवत् कामत्वम् उच्यते। शिवस्यपि कामत्वम् एवं तृतीयया रीत्यापि शिवस्य कामत्वं साधितम्। यतो यथा जायया संपरिष्वक्तः न बाह्यं वेद न चान्तरं। जायया यथा जायया संपरिष्वक्तः न बाह्यं वेद न चान्तरम्। एवमेव कामकलायाः कामात्मनः परमेश्वरस्य शक्तिशबलितस्य शक्तिसम्पृक्तस्य एव परमेश्वरस्य कामत्वम् इति तृतीयो अर्थः। उत्तरतन्त्रे भैरवोऽहं कुलोऽहं वै बिन्दुस्त्वं नादकुण्डली उभयो सङ्गमो योऽयं परानन्दस्वभावकः। तो आत्मनः पारमार्थिकं रूपं पार्वत्यै शक्त्यै ज्ञापयन् भगवान् शिवः कथयति, अहं भैरवः। तत्र भ्रीयभरणात् भैरवः भरणं भवति व्यापनं सम्पूर्णं प्रपञ्चजातं मया संभृतं मया व्याप्तम् अतएव अहं भैरवः। कुलोऽहम् अकुलं शिव इत्याहुः। कुलं शक्तिरित्याहुः। अकुलं शिवमुच्यते। कुलोऽहं कुलः नाम शक्तिः। तो तच्च शक्तिः अपि शिवस्त्वं शक्तिस्त्वं त्वमसि समया त्वं समयिनी अन्यत्रापि एवं व्याख्यातं। बिन्दुस्त्वं त्वं बिन्दुः। पार्वत्यै स्वात्मनः पारमार्थिकं रूपम् उपदिशन् शिव एवं कथयति, हे पार्वती, हे भगवती, हे देवी, त्वं अहं बिन्दुः त्वं नादकुण्डली। अत्र अस्य अन्वयः बहु अवधानपूर्वकम् अपेक्षते। उभयो सङ्गमो योऽयं परानन्दस्वभावकः। मम भैरवस्य मम कुलस्य कुलव्यापकस्य बिन्दुरूपस्य त्वं नादकुण्डली। नादरूपेण या हर्निशं मनाहतादि स्थानिचक्रेषु नादात्मना या कुण्डलिनी शक्तिः नदति, तत् तव रूपम् आवयोः सङ्गम सहस्रारादौ योऽयं परानन्दस्वभावकः। आवयोः यः सङ्गमः तद्भवति परानन्दः।
तो यतो हि शिवः शक्त्या अविनाभावः अतः शिवः एव कामः इति अर्थरत्नावलीकारस्य मतं वर्तते। तथा आरण्यकेऽपि सामरस्य सुखोदाहरणत्वेन लौकिकाम् असुखम् उदाहरितम्। तो अत्र बृहदारण्यके यत्तद्यथा प्रियया सम्परिष्वक्तो जायया सम्परिष्वक्तो न बाह्यं किञ्चन वेदनान्तरं लौकिकाम् असुखम् उदाहरितम्। सामरस्य सुखम सामरस्य और स्त्री पुं व्यवायजन्यम सुखम उभयो स्त्री पुं व्यवायजन्ये सुखे का न्यूनता। तो तत्र एकः कश्चित् अस्माकं गुरुकल्पः स्वामी आसीत्। तेन कथितं यदि स्त्री पुरुष स्त्री पुं व्यवायजन्य सुखे परमता स्यात् चेत् तो तस्य सकृदेव परमानन्दस्य प्राप्तिः कथं न भवति पुनः पौन्येन तस्यावृत्तिः कथं भवति। यतु तर्हि एवं साध्यते यत् स्त्री प्रसंगजन्यः स्त्री व्यवायजन्यः सुखः परमः तस्मिन् परमता नास्ति। यतो हि बारं बारं तस्य आवृत्तिर्भवति तस्मिन् बारं बारं जनः प्रेर्यते। नो चेत् सकृदेव मोक्षेण सकृदेव जनानां परमता परमसुखस्य प्राप्तिः स्यात्। अतएव लौकिक कामसुखम् उदाहरितम्। अत्र तद् यथा प्रिया परिशक्तो न बाह्यं किञ्चन वेदनान्तरं जाया परिशक्तः तत्र प्राज्ञः किञ्चन संवेत्ति तुरीयः सत् सर्वदृक् सदा। एभ्यः यः उत्थितः प्राज्ञः किञ्चन संवेत्ति तुरीयः सत् सर्वदृक् सदा। अत्र प्राज्ञः तत्र बाह्याभ्यन्तर किमपि यथा न जानाति तथैव तस्य सुखस्य किञ्चित् न्यूनत्वं वर्तते। किञ्च आगमिकानां मते सृक्चन्दनमनितादि सुखानाम् अर्थात योषित लौकिक काम अर्थात योषित काम सुखम अस्य उदाहरणत्वम् येन एव तत्र प्रस्तुतम्। उपायो यम अवताराय मूर्खस्तं मन्यते विधिः एवं लिखति कः कल्लटः। ये केवलं शिष्याणां स्थूलानां यतो हि सर्वेषां बुद्ध्यादौ साधारण लौकिक कामसुखम् एव तावत् व्याप्नोति तो तस्य विषयेण पारमार्थिकम् आनन्दं ज्ञापयितुम् एवम् उपक्रमः भवति उदाहरणं भवति। उपायोऽयम् अवताराय मूर्खस्तं मन्यते विधिं। तथा श्रीविष्णु किं वर्तते तथा विष्णु पुराणेऽपि सामरस्य सुखस्य उदाहरणत्वेन स्त्रीसुखमेव उदाहृतम्। कुमारी स्त्रीसुखं सदा। तत्र कुमारी स्त्रीसुखं यथा अत्र कुमारी स्त्रीसुखं यद्वा कुमारिकायाः ये तत्र तत्र अनभिज्ञाः कुमार्यः स्त्रीसुखं न जानन्ति स्त्रीसुखम् एव उदाहृतं तद्वदस्य उदाहरणमेव नास्ति इत्यस्मिन् प्रसङ्गे पुराणेऽपि सामरस्य अस्य सुखस्य उदाहरणमेव अत्र वर्तते। स्त्रीसुखमेव उदाहृतं कुमारी स्त्रीसुखं यथा न जानाति एवं वक्तव्यं। न जानाति तथैव परमानन्दं कोऽपि एवं वचोभिः निरूपयितुं न शक्यते। केवलम् अस्य किं बहुना बिन्दुद्वन्द्वाद् द्वैधीभावजं परमसुखेन लौकिकसुखलवम् अखिलम् इति। बिन्दुद्वन्द्वात् द्वैधीभावजं परमसुखेन तत्र सुख तत् भवति भोक्ता एव भोग्यरूपेण सदा सर्वत्र अवस्थितः। भोक्ता एव स्वस्मनि भोक्तृभोग्यविभागं परिकल्प्य भोगाय प्रवृत्तः भवति। तो एकस्मिन्नेव वस्तुनि शिवशक्तिविभागे सति तत्र भवति द्वैतम्। बिन्दुद्वन्द्वात् द्वैधीभावजं परमसुखम्। तो अन्यत्र विवरणकारं मतेऽपि वस्तुतः सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र आनन्दं ब्रह्म तत्र आनन्दं केवलं दुःखस्वरूप निराकरणाय भवति। वस्तुतः ब्रह्मानन्द नाम नास्ति किमपि। आनन्दः ये भगवत् तत्र स्वरूपलक्षणायाम् आनन्द यत् उक्तं तत् आनन्द केवलं दुःखस्वरूपत्व
व्यावर्तनाय वर्तते अथवा निरतिशयवरेण्यत्वादि साधनाय एव आनन्द इति पदं तत्र उपन्यस्तं। वस्तुतः आनन्दं नाम नास्ति किमपि, यतोहि आनन्दे तत्र ग्राह्यग्राहकभेदमन्तरेण प्रमेयभेदमन्तरेण आनन्दस्य उच्छलनं न भवति। तो ये आत्मक्रीडा, आत्मरतिः, आत्ममिथुनः तत्र केवलम् अस्य आनन्दस्य उदाहरणानि एव सन्ति, अन्येभ्यः परिकल्पयितुं न शक्यते। परमसुखमेव नैर्मल्यतया सुखं सिद्धं। तत्र आत्मरतिः, आत्मक्रीडा, आत्ममिथुनः भवति जीवन्मुक्तस्य लक्षणानि। आत्मनि रमति न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। किमपि तेन अर्थव्यपाश्रयत्वेन बहिस्थितानां स्वच्छन्दवनितादीनाम् अपेक्षा न भवति जीवन्मुक्तस्य। आनन्दमेव आनन्दं ब्रह्मणो रूपं न विहेति कतश्चन इत्यपि आनन्दं ब्रह्मणः रूपं तत्र केवलं ये लक्षणाया एव तत्र प्रोक्तं, स्वरूपलक्षणाया प्रोक्तम्। आनन्दं नाम ब्रह्म सदादि विशिष्टः सत्यज्ञानमनन्तं ब्रह्म इति उक्ते असद्व्यावर्धनाय तत्र जडत्वव्यावर्धनाय दुःखित्वाव्यावर्धनाय एतेषां ग्रहणं भवति। न हि तत्र आनन्दं नाम यथा ये विषेन्द्रियसन्निकर्षजन्य आनन्दस्य समतुल्यता तत्र नास्ति। केवलं तान्त्रिकाः भक्ताः द्वैतिनश्च एवं द्वैतिनः भगवतः आनन्दरूपं विग्रहं विच्छन्ति। यथा आनन्दात् एव खलु इमानि भूतानि जायन्ते, आनन्देन जातानि जीवन्ति, आनन्दं प्रयन्नपि संविशन्ति इति एतेषां भवति। तो आगमिकानामपि एवमेव मतं वर्तते। तो तत्र आगमः अत्र द्विधा परिकल्पिता। एक तो विभागजन्यम् आनन्दम्, अपरा भवति आनन्दविश्रान्तिः चमत्कार इति पर्यायत्वेन स्वप्रकाशात्मनः शिवस्य स्वात्माभेदेन अभ्युपगमः भवति आनन्दः। तो अस्तु तावत् तदधस्तात् स्थितापि सपरार्धस्वरूपिणी कुण्डलिनी चिद्दण्डरूपिणी तदिच्छया यदृच्छया पशूरस्य मलावृतस्य पाशं विश्लेषयन्ती निजपदं स्मारयन्ती समरसभावेन स्थितं परमानन्दबिन्दुभावं नयति सा कला। चात्य अस्य मूलम् एकवारं पुनः पठनीयम्। भोवी जी, जी स्वामी भोवी जी, जी स्वामीचरण। भोवी भट्ट जी सन्ति किम्? अच्छा, इदानीं मम ध्वनिः तत्र सम्यक् प्राप्नोति? एवम् आचार्य, अस्माकं कृते तु प्राप्नोति एव। अच्छा अच्छा, जी स्वामीचरण। कुरापि श्रुतं भवता अस्मात् पूर्वम्? एवम्। अच्छा, श्रवणं। तो तर्हि तु काम इति व्याख्यातं। काम नाम अत्र धर्माविरुद्धभूतेषु कामोऽस्मि भरतर्षभ इति उक्त्या भगवता श्रीकृष्णेनापि आत्मनः कामात्मकत्वं प्रोक्तं। धर्माविरुद्धभूतेषु तत्तु वर्तते। इदानीं कामकला इत्यस्य को अभिप्रायः? काम एव स्यात्। कामकला इत्यनेन किं किं सेत्स्यति? कला इति पदस्य अत्र किमर्थम् अध्याहारः क्रियते बहुधा? कला तद्विवर्तभूतबिन्दुद्वयं कामो बिन्दुः शिव समरसतया स्थितः। कामः नाम अत्रापि आगमिकानां मतेऽपि कामो नाम बिन्दुः शिवसमरसतः शिवयोः सामरस्यत्वेन अविनाभावरूपेण स्थितः भवति कामः। नो चेत् यदि इच्छाशक्तिः न स्यात् तर्हि सुषुप्त्योन्मेष एव न स्यात्। उपनिषद्रीत्यापि सोकामयत्। तान्त्रिकाणां मते अपि स्वेच्छाया प्रथमा त्रुटिः। तो तत्र इच्छाशक्तिरेव अत्र स्वातन्त्र्यशक्तिः। स्वातन्त्र्यशक्तिः भवति
प्रकाशविमर्शरूपं शिवरं समरसतया स्थितः कामः तस्य कला किं तद्विवर्तभूतबिन्दुत्वयं शक्तिरूपं कामः तस्य कला कामस्य शिवयोः बिन्दुभूतं शिवशक्तिरूपम् ईषत् पार्थक्यं यथा शब्दार्थयोः पश्यन्ती दशायाम् अर्धमृगलवत् ईषत् पार्थक्यं भवति तद्वत् कामस्य कलात्मकत्वेन समरसीभावापन्नस्य शिवस्य बिन्दुरूपस्य विवर्तभूतबिन्दुत्वयं शक्ति शिवशक्तिरूपम् तत्र मुख्यतया शब्दार्थयोः एव विवर्तः अत्र स्वीक्रियते शिवशक्तिरूपं चन्द्रसूर्यात्मक प्रकाशविमर्शरूपं परमबिन्दुप्रापकम् प्रकाशबिन्दु इत्यनयोः परमबिन्दोः प्रापकत्वं संहारक्रमेण सृष्टिक्रमेण बिन्दुः रूपकामः शिवशक्ति सामरस्यात्मकः शिवशक्तिरूपेण अर्थात किंचित शब्दार्थयोः पार्थक्ये पश्यन्ति सर्वथा संहृतक्रम पश्यन्ति किं सूक्ष्मावागनपायिनी भद्र्यरिमते किं वर्तते सूक्ष्मावागनपायिनी सर्वतः संहृतक्रम क्रमः अत्र शब्दार्थयोः क्रमः तत्र शब्दः भवति विमर्शार्थरूपिणी शक्तिः और अर्थः भवति प्रकाशार्थरूपी शिवः तो अनयोः परमबिन्दुप्रापकत्वं भवति तदधस्तात् स्थितापि सपरार्धस्वरूपिणी सपरार्ध हकार हकारस्य अर्धहकाररूपिणी कुण्डलिनी चिद्दण्डरूपिणी अत्र चिद्दण्ड इति कुण्डलिन्याः तत्र किं भवति प्रसुप्तभुजगाकार इति दण्डरूपेण मूलाधारम् आरभ्य सहस्रारपर्यन्तं दण्डवत् भवति अत्र चित् अण्ड इत्यस्य तु प्रसङ्गः नास्ति अतएव चित् दण्ड इति अस्य चिदण्ड इति प्रसङ्गः सम्यक् न प्रतीयते यद्वा चिदण्ड इत्यस्य मयूराण्डरसन्न्यायेन यस्मिन् कुण्डलिनी रूपिण्यां पश्यन्ती दशां परादश पश्यन्ती दशामापन्नायां शक्त्यां सम्पूर्णं नीलपीतादिवैचित्र्यं निगृहीतं वर्तते अतएव चिद् अण्डरूपिणी यद् कस्मिंश्चित् कुण्डलिनी जागरण पद्धत्याम् एवमपि विद्यते यत् कुण्डलिनी 36 तत्त्वगृहीतां कुण्डलिनी शक्तिं गुरूपदिष्ट नादानुसन्धानादि स्वगुरूपदिष्ट मार्गेण उत्थापयेत स्वगुरूपदिष्ट मार्गेण कुण्डलिन्या उत्थापनं भवति 36 तत्त्वगृहीतत्वात् चिद् अण्ड एवं विच्छेदः अपि समीचीनं प्रतीयते कथं भगवन् चिद्दण्ड इत्यस्य उभयार्थयोः तत्र समावेशः आचार्ये कृत एव उभयसमावेशः भवितुम् अर्हति आचार्य चिद् अण्ड इत्यस्यापि अमन्यात् मयूराण्डरसन्न्यायेन भवद्भिरुक्तं पुनश्च अण्डाका तत्र दण्डरूपेणापि सुषुप्तायाः कुण्डल्याः तत्र एकाकारतया सहस्रपर्यन्तं दण्डभावोऽपि सम्यगेव तदिच्छया यदृच्छया पशोरस्य मलावृतस्य पाशं विश्लेषयन्ति निजपदं स्मारयन्ति समरसभावेन स्थितं परमानन्दभीदुं बिन्दुभावं नयति सा कला अत्र कलयति अत्र कल शब्दसङ्ख्यानो कल अवयवार्थम् अपि भवति कला इति पदस्य तो तदिच्छया परमेश्वरेच्छया यदृच्छया तो परमेश्वरस्य इच्छा एव यदृच्छा यदि तस्य चिति स्वतन्त्रा विश्वसिद्धि हेतु इति उक्त्या यादृच्छं भवति इच्छाशक्तिः तो अस्य पशोः मलावृतस्य पशोः पाशं विश्लेषयन्ती निजपदं स्मारयन्ति अत्र पशुपाशस्य विश्लेषाय यतोहि शिव एव पाशाच्छन्नः स्वयं पाशबद्धः जीवशिवत्वं प्राप्नोति अर्थात् नाट्यते स्वमहिं यत् शिवः यदानीं जीवशिवतां प्राप्तः तदानीं तेन शिवत्वं न विस्मर्यते यतोहि सद् शिव एव वस्तुतः चितिरेव चिते संकोचापन्नाः चित्तम्
तो तत्रापि आत्मनः चितिस्वभावं न विस्मारयति चिति केवलं स्वभावप्रच्छादनम् एव तत्र भवति किन्तु पशोः यावत् पशुविश्लेषः न भवति पशुपाशानां छेदनं न भवति तावत् आत्मनः शिवस्य आत्मनः शिवभावं सम्यक् प्रत्यभिज्ञातुं न शक्यते अत एव सा परमेश्वरी यदिच्छया इति इत्यनेन भगवत्याः कामकलायाः अपि अनुग्राहकात्मकत्वं सूच्यते आचार्य जी भगवत् आत्मप्रच्छदनलीलायां संसक्तस्य वा एक एव तर्हि यथा नाट्यादिकाले अस्माभिः अन्यनाट्यं विधीयते तर्हि स्वस्वरूपविस्मरणं तु नैव भवति तर्हि शिवस्यापि आत्मप्रच्छादनलीलायां स्वस्वरूपविस्मरणे सति तत्र जीवभावता कथं सेत्स्यति यतोहि सः स्वयमेव तत्र आवृता सन् ज्ञानम् एव शोभने जीव शिवः इति केचित् स्वेवागमेषु वर्तते सर्वत्र जीव शिवः इति पदं न युज्यते जीव शिव केवलं मातृकाचक्रविवेके और दित्रासु अन्यत्र ग्रंथेषु जीव शिव इति पदार्थः आयाति तो जीव शिव एव तत्र वस्तुगत्या अर्थगत्या जीव शिवः नाम शिव एव जीवभावम् आपन्नः आत्मनः शिवत्वम् अविस्मारयन् यदा व्यवहरति लोकयात्रा राजा कश्चित् राजा निशाटनादौ निशाचर्यायां स राजा सैनिकादि भटादि राजभटादि वेशं धृत्वा स्वराज्ये सुखं विहरति तद्वत् निशाटनादिवत् स परमशिव एव संकोचम् आपन्नः जीवशिवतां प्राप्नोति तत्र जीवशिव इति जीवभावं न आप्नोति शिव एव जीवशोता अर्थात् आत्मनः आत्मानं संकुचित स्वभावत्वम् आत्मानं नाटयति और स्वभावं गोपायति आच्छादयति यथा तदुत्तरं चरित्रे कश्चित् प्रसंगः आगच्छति भगवत्याः जनकनन्दिन्याः विरहातुरः भगवान् रामः कस्मिंश्चित् वृक्षमूले स्थितः बारं विप्रलम्भेन विप्रलम्भकर्षितः भगवान् श्रीरामः स्वभावं विस्मारयति विहातात् हे राम इति सौमित्रियेन लक्ष्मणेन प्रबोधितः सन्नपि स भगवान् विसंज्ञः कः रामः इति उच्चारयेत् तद्भवति विप्रलम्भस्य पराकाष्ठा किन्तु तत्र आत्मनः रामावतारत्वं तेन भगवता विस्मारितं किन्तु आत्मनः यथा भगवान् आत्मनः नित्यशुद्धबुद्धमुक्त परब्रह्म एव रामरूपेण अवतीर्णः इति यावत्तु विस्मारयितुं न शक्यते अपि विप्रलम्भेन रामत्वं विस्मार्य विसंज्ञेन रामेण आत्मनः ब्रह्मभावः विस्मारयितुं न शक्यते आचार्य तत्तु लीला रूपमेव यतोहि तत्र सति प्रसंगे यथा सत्याः तत्र स्वरूपं दृष्ट्वा कि रामो न लुलुभे तेन ज्ञायते यत् आस्वरूपं न विस्मारयति केवलं नाटयत्येव इत्येव तत्र ग्राह्यं भवति अत्र तु आचार्य जिज्ञासा अस्ति जीवाणवः अथवा अणुरूपाः ये चैतन्यरूपेण भाविताः वयं सर्वे तर्हि आत्मस्वरूपं न जानीमः अत्यन्तं विस्मृत इव भाति तर्हि एकत्वे सति नानात्वं पुनः सिमतुल्यो ज्ञायते अत्रापि तुल्यतायाः प्रश्नः सति द्वैते तुल्यता न तु ऐक्ये तुल्यता तर्हि अत्र ये जीव शिवः इति उक्ते अर्थगत्यापि शिव एव जीवभावापन्नः आत्मनि कंचुकितत्वम् आत्मनः कंचुकितत्वम् आत्मनः उरीकृत्य शिव एव जीवभावं नाट्यते स्वयं शिवे किमपि तत्र पाशादिप्रसङ्गः पाशप्रसङ्गः शिवस्य न भवति तर्हि पाशाच्छेदन प्रसङ्गः तत्र कृतं स्यात् जीवस्य एव स्मारकत्वं यथा प्रोक्तं कि भो अनुभावं प्राप्तः जीवः वयं नाना अणवः शिवः परमेश्वरः जीवकीश समान इति भ्रमेण ग्रस्तः जीवः शक्तिपातादिविधौ जीवः
अन्तःकरणसम्भिन्नं बोधं शिवेन शिवस्य तुल्यतां नीयते। तद्वत् मायीयं करं किञ्चित् द्वितीयद्वैत मायीये भवति द्वैतप्रथा। आणवे भवति आत्मनः संकुचितत्वं, मायीयमले भवति भिन्नवेत्यप्रथात्वं भवति मायीये, और शुभाशुभ वासनामयत्वं भवति कार्मणमले, कार्मिकमले। तो एभ्यः उत्तीर्णः शिवः, एभ्यः उत्तीर्णः शिवः नित्य, एभ्यः सदैव अपरामृष्टः, जीवः एभ्यः परामृष्टः। तो जीवः एभ्यः शक्तिपातादिविधौ तत्र अस्मिन् प्रसंगे शिव एव गुरुः, गुरुरूपेण गुरुना वेदशक्तिपातेन छिन्न पाशः और छिन्न मलादिभ्यः प्रमुक्तः, मलेभ्यः विश्लिष्टः स एव शिवः, यः पुरा आत्मानं जानाति स्म, आत्मनः परिचिन्नत्वं जानाति स्म, स एव इदानीम् आत्मनः नित्यशुद्धबुद्धमुक्तस्वभावं जानाति। परिच्छिन्नत्व भावः स्वाभावेन स्वभावेन सति तत्र निवृत्तिर्न स्यात् यदि आगन्तुकश्चेत् केन कृतः। तत्तु भवति भ्रमेण, किन्तु मोहवशादस्मिन् किं भवति न सन्ति अति, किन्तु मोहवशादस्मिन् दृष्टेऽप्यनुपलक्षिते। तत् मोहः भवति भिल्लराजपुत्रन्यायेन। भिल्लः स्वात्मानम् आत्मनः राजपुत्रत्वं विस्मार्य अहं भिल्ल एव इति व्यवहरति। पश्चात् अभियुक्तेन, अर्थात् अभियुक्तानां मुखात् प्रयोज्य वृद्धात् आत्मनः राजपुत्रत्वं ज्ञात्वा भिल्लत्वभ्रमं प्रजहाति, परित्यजति। एवमेव पाशबद्धः जीवः शिवरूपेण गुरुणा शक्तिपातादिविधौ उपकृतः अनुगृहीतः पाशमुक्तः सन् आत्मनः नित्यशुद्धबुद्धमुक्तस्वभावं प्रत्यभिजानाति। एवम् आचार्य, किन्तु आचार्य शिवस्य ऐक्यात् रूपतया पाशबद्धतया तस्य भिन्नरूपतायां केवलं विवर्त एव स्यात्, वास्तविकी स्थितिर्नास्त्येव। नास्ति, वास्तविकी स्थितिः तु नास्ति एव। सत्यम् एवं नहीं, अत्र प्रसंगः वर्तते काम एव स्यात्। भवता ये महता आर्यभट्ट्या अर्थरत्नावलीकारेण कामस्य महत्त्वं शिव एव कामः इति यावत् प्रतिपादितं। तो काम एव स्यात्, कामकला इत्यस्य कोऽभिप्रायः? कला इति पदस्य अत्याहारः किमर्थं क्रियते? तो तत्र कला इति परमेश्वरः कामः समरसभावेन और परमानन्दबिन्दुभावं यदानीं प्राप्यते, यदिच्छया पशोरस्य मलावृतस्य पाशं विश्लेषयन्ति, निजपदं स्मारयन्ति, समरसभावेन स्थितं परमानन्दबिन्दुभावं नयति, सा कला। एवं कामकलारूपम् इदमक्षरम् परमकामप्रापकं तदैव तत्त्वप्रवरम् इत्युक्तं निःशेषादिगुरुणा परमशिवेन इति भावः। इत्थं निष्कलोपासनायामपि कामकला विनियोगः। तत्र निष्कलोपासनायां यदि कस्यचिदेवं शङ्का स्यात्, यदि निष्कलोपासनायां कामकलायाः कोऽभिप्रायः, तस्य आश्रयभेदः वर्तते। कामनाया आश्रय अन्तःकरणं वर्तते। अन्तःकरणस्य अन्तःकरणे आश्रितस्य कामनायाः अन्तःकरणसम्भिन्नबोधस्य प्रापकत्वं कथं शक्यते? तत्र उच्यते स्वमुद्रया शक्तिचयतु जातं खेचर्या शक्तिचक्रं तु क्षमस्व इति विसर्जयेत्। अत्र अस्माकं पद्धत्यामपि कश्चित् निष्कलोपासनायामपि कामकलाया विनियोगः, अर्थात् ये निष्कलाः निष्कलं कीर्तयति अस्तु, अर्थात् निष्कलोपासनायामपि कामकलायाः विनियोगः वर्तते। क्षमस्व इति विसर्जयेत्। पराम्बरे कुण्डलिनी रूपेण चरति इति कृत्वा खेचरी इति दिव्या नाम। तत्र पराम्बरे एकः भवति चिदाकाशः, स्थूल आकाशः, सूक्ष्माकाशः
और तृतीयं भवति चित्ताकाशः, चिदाकाशः, परमाकाशः। परमाकाशः भवति कुण्डलिन्याभ्यन्तरे, स्थूलचिदाकाशः भवति पञ्चभूतावच्छिन्नः आकाशः, चतुर्भूतावच्छिन्नः यदि आकाशः स्वयं स्वात्मानं नावच्छिन्नति, आकाशो आकाशः इति उक्त्या। और पंचभूतानां तत्र सूक्ष्माकाशः पृथिव्यादीनां पञ्चचतुर्त्रिद्विः एक इति गुणान् आहत्य सूक्ष्मम् आकाशं व्याप्नोति। चित्ताकाशं भवति चित्तं, चित्ताधिष्ठितम् आकाशं। चित्ताकाशं तत्र वेदान्त प्रक्रियासु तु भिन्नम् एव भवति, किन्तु चित्ताकाशं तदनन्तरं भवति, चित्ताकाशानन्तरं भवति चिदाकाशः। चित्ताकाशादपि सूक्ष्मतरं चिदाकाशः, चैतन्यम् आकाशश्च चैतन्यात्मना आकाशरूपेण सम्पूर्णं प्रपञ्चं व्याप्नोति, तस्य नाम चिदाकाशः। तस्यापि परतरः भवति परमाकाशः। स च पराम्बरः परमाकाशः कुण्डलिनीरूपेण चरति। यदानीं कौण्डलिनी उन्मेषः भवति, कुण्डलिन्याः यदानीम् उन्मेषः भवति, तदानीं स्थूल सूक्ष्म चिदाकाश पराकाश इति क्रमेण आकाशः सूक्ष्म उत्तरोत्तरभूमिकाम् आरोहति। तो तत्र पञ्चाकाशानां बीजमन्त्राः सन्ति। हकारः, सकारः, हकारः, फकारः, रकारः। तो ऐंकारः एतान् व्याप्नोति। एवं खेजरी बीजं निष्पद्यते। पराम्बरे कुण्डलिनी रूपेण चरति इति कृत्वा खेचरी इति देव्या नाम। तत्र खेचरी नाम खेषु दिक्षु चरति इति नहि, तस्याः खेचर्या या मुद्रा पूजा काले पूज्यत्वेन दर्शिता इति भाव। केषाञ्चित् मते बीजाक्षराणां चिन्तनम् एव खेचरी बीजं, खेचरी बीजेन तासां मुद्रा मुदं राति तेन यदि आत्मनः सर्वव्यापकत्वानुसन्धानेन दुःखहानिर्भवति, परमानन्दस्य किं भवति संप्लवः भवति, तद्भवति मुद्रा। तो तत्र करपादादिप्रक्षेपेण मुद्रादिनिर्माणम् अनावश्यकम्। खेचर्या मुद्रया देवी चक्रं प्रणम्य विसृजेदित्यपि दर्शयति। तो खेचरी मुद्रा, तत्र संहार मुद्रा कस्य अर्थरत्नावलीकार मते खेचरी मुद्रा और अस्य ऋजुविमर्शनीकार मते खेचरी मुद्रा एव संहार मुद्रा। संहार मुद्रा भवति खेचरी मुद्रा सर्वेभ्यः ज्ञायते। खेचरी श्रीचक्रोपासनां कुर्वन्ति सर्वेभ्यः खेचरी मुद्रा ज्ञातो। संहार मुद्रा एवं निर्मीयते। खेचरी मुद्रा संहार मुद्रा इत्यनयोः बहुभेदाः वर्तते। तो क्षमापयेत् अनेन विसर्जनम् अपि प्रोक्तं, क्षमापनम् अपि प्रोक्तं। क्षमस्व विसर्जयेत् इति खेचर्या संहार मुद्रया। तो अत्र खेचर्या संहार मुद्रया इति अग्रे पठ्यते। श्रीरहस्य गुरुनीत्या गुरूक्तनीत्या भेदेन क्षणपरभावितम् असमुदप्रमादं क्षमस्व इति बहुधा प्ररोच्य खेचर्या संहार मुद्रया महाप्रकाशो चिन्मये स्वात्मनि विसर्जयेत्। अपराध क्षमापन मुद्रा एवं भवति। ये अपराध क्षमापन मुद्रा भवति, संहार मुद्रा भवति और खेचरी मुद्रा उक्तमेव। तो त्रिश्रीणाम् अत्र अर्थरत्नावलीकारेण ऋजुविमर्शनीकारेण त्रिश्रीणाम् एकस्मिन्नेव अन्तर्भावः कृतम्। यद्वा आदौ क्षमापणं, तदनन्तरं विसर्जनम् और तदनन्तरं स्वमुद्रया शक्तिचक्रं खेचर्याद्याश्च योजयेत्। तो स्वमुद्रा अत्र किं? शक्तिचक्रं खेचर्याद्याश्च योजयेत्। स्वमुद्रया कामकलात्मना, कामकला अस्मिन् कापि मुद्रा न भवति। भावितकारणरूपमहाशक्तिरूपया स्वमुद्रया स्वभूतया मुद्रया सह शक्तिचक्रम् आराधितम् अणिमादिमहादिव्यन्तं शक्तिचक्रं भावयेत् इति वाक्यशेषः। विचरिताश्च विरचिताश्च मुद्रा परमकारणमहाशक्तिरूपया स्वसंवितरूप परमार्थया स्वभूतया मुद्रया सह योजयेत् एकीकुर्यात्। तो अत्र ऐक्यं भवति,
त्रिश्रेणां संहार मुद्रायाः, अपराध क्षमापिनी मुद्रायाः और खेचरी मुद्रायाः। खेचरी मुद्रया तु विसर्जनं भवति। यतो हि कुण्डलिन्याः अभ्यन्तरे परमाकाशात् सर्वापीमा देव्याः निर्गताः श्रीचक्रादौ यन्त्रविग्रहादौ समर्चिता पूजिता तर्पिता नमस्कृताः पुनः तत्रैव सङ्घ्रियन्ते, तत्रैव विसृज्यन्ते। अत्र यत्र ब्रह्मादयो देवा तत्र गच्छ सुरेश्वर वन्यादि उद्वासनादिवत् अत्र कश्चित् लोके लोकान्तरे अन्यलोके देवीनां विसर्जनं न भवति। स्वमुद्रया शक्तिचक्रं स्वमुद्रा स्वमुद्रा इति को अर्थः? मुद्रा शक्तिदेवीनां चक्रं समूहं पूजाकाले चतुरस्र ब्राह्म्यादिदेवीनाम् अनन्तरं पूजनीयम् इत्यनेन दर्शितम्। तो इदानीं कास्ता इत्याहुः खेचर्याद्याः मुद्रा खे आकाशे। अत्र आदि इति पदेन अन्ये ये मुद्रा सर्वसङ्ख्योणी सवित्राणि सर्वाकर्षणी इत्यादीनां विसर्गसमये अर्थात् विसर्जने तन्न भवति। खेचरी आदि, अत्र खेचरी आदि आदौ येषां खेचरी आदि और तदनन्तरं खेचरी और सर्व बीज मुद्रा, सर्वयोनि मुद्रा और सर्वत्रिखंडी एवं खेचरी आदि येषां तत्र विसर्जयेत् इति खेचर्या संहारमुद्रा भवति। नो चेत् खेचरी आदि येषाम् इति तु एवं सर्वसंक्षोभिण्यादि इति पदं स्यात्। क्षमस्व इति अस्य अयं भावः स्वानुभूति संवित स्वभावम् अकृत्र परमहंतामर्षमयं भवद्रूपं बहिर्दन्तया उल्लास्य चक्रे निज निज पदेषु पतन्तु इमाः करणवृत्तयः उल्लसिता मम क्षणमपि शमनागपि मयि बभौ तदविभेदरसख्यति साहस। तो ये अत्र क्षमस्व इति क्षमापनं तत्र भवति। ये लौकिकानां प्रसंगे क्षमापनं नाम मध्ये द्रव्यलोप आज्यलोप विधिलोप कर्मलोप एतेषां लोपजन्यानां प्रायश्चित्तं भवति क्षमापनेन। सर्वान्ते क्षमाप्यते। अन्तः बहिः संस्थितैः तत्र अपराध क्षमापनम्। पारमार्थिके पक्षे अत्र शिवस्तोत्रे उत्पलदेवाचार्यस्य ये अभेद रसक्षति साहसम् एव अपराधः क्षणमपि शमनागपि मयि बभो त्वदविभेद रसक्षति साहसम्। यदानीं निज निजे अत्र शैवागमिकानां यथा भगवता प्रोक्तम् इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् इन्द्रियाणां बहिर्गत्या चलित्वा यास्यति कुत्र सर्वं शिवमयं जगत्। एवं शिवत्वं संपूर्णे जगति शिवत्वं परिभाव्य कर्णेन्द्रियादीनां स्वस्वव्यापारे व्यापृतासु सत्सु व्यापृतेषु सत्सु अपि शिवाविना भावे बाधा नैवायात्। तो क्षणमपि शमनागपि मयि बभूत् त्वदविभेदरसक्षति। त्वद अविभेदरस तत् रस एव तत्र चमत्कार आनंद विश्रांति पर्यायः। तो त्वदविभेद एव रसः। शिवाविना भाव शिवेन शिवस्य स्वात्मा भेदेन अभ्युपगम एव रसः। तत्र स्वात्मा भेदेन अभ्युपगमः कदाचित् न तत् अस्मिन् कदाचित् कत्वं न स्यात्। तो तद्विभेदरसक्षति साहसं तस्य अविभेदरसस्य क्षयः मा भूत् तस्य साहसमात्रम् अपि न स्यात् इति कृत्वा क्षणमपि शमनागपि मयि बभूत् तद्विभेदरसक्षति साहसम्। निज निजेषु पदेषु पतन्ति मा कर्ण वृत्तयः उल्लसिता मम कर्णशब्दस्पर्शरूपरसगन्धादिभ्यः गन्धादीनां सस्वविषयेषु धावमानेषु सतसु अपि कर्णवृत्तीनां तत्र शिवा अविभेदः न भवति इति श्रीरहस्य गुरूक्तनीत्या भेदेन क्षणभावितम् अस्मत्प्रमादं क्षमस्व। तत्र प्रमादः अस्य क्षणभावितम् अस्मत्प्रमादं शिवस्य व्यापकत्वानुसन्धानराहित्यम् एव अत्र प्रमादम्। शिवस्य व्यापकत्वेन कापि बाधा? शिवस्य व्यापकत्वे आत्मनः स्वप्रहात् आत्मनः शिवस्य व्यापकत्वे यः भ्रमः भवति देहादितादात्म्येन
तादृशः अपराधः अस्माकं क्षमस्व। खेचर्या संहारमुत्रया महाप्रकाशमिव चिन्मयी स्वात्मनि विसर्जयेत् तन्मयं भावयेत् इति शिवम्। एवं रज्जुमिव ऋषिण्यां नित्या षोडशी कारणवे शिवानन्दपरामृष्टः प्रथमपटलो गतः। तो अत्र अस्य प्रयोगः अस्य टिप्पण्यां वर्तते। पराम्बरे कुण्डलिनीरूपिणे चलति इति कृत्वा खेचरी इति देव्या नाम। तत्र खेचरी काचित् देवी भवति अथवा मुद्रा देवी भवति। मुद्राणामपि मूर्तत्वं भवति। यथा यथबद्धमुद्राः श्रीचक्रस्य भूपुरस्य तृतीयरेखायां पीतवर्णाः देव्यः नवमुद्राशक्तयः हालनवकं मुद्राशक्तयः आसां यथा तथबद्धमुद्रा श्री तत्र भवति सर्वशङ्खोमणि मुद्रा निबध्य भवति सर्वशङ्खोमणि देवी सविद्राणि मुद्रा निबध्य भवति सविद्रावणि एवं भवति। आसामपि देवीत्वेन देवी बुद्ध्या आसामपि पूजनं क्रियते और पूजिताः शक्तिचक्रं तदनन्तं प्रणम्य क्षमस्व इति प्ररोच्य प्रपूजितं देवी चक्रं विसर्जयेत् इति भावः। विसर्जयेत् इति यथा आवाहनादि मुद्रा आसीत् यया रीत्या आवाहनं कृतं प्रवहननाडी रन्ध्रेण प्रवहननाडी इडा पिङ्गला इत्यादि मार्गेण चैतन्यं बहिर्निर्गम्य ये वस्तुतस्तु ये वृत्तिः भगवत्याः अपि पारमार्थिकं रूपं भवति। सुषुम्नान्तर्गतं विवेकवृत्त्यवच्छिन्न चैतन्यरूपिणी भगवती एव तत्र महात्रिपुरा इति नामधेया महात्रिपुरेश्वरी नामधेया भवति। सा चक्रविग्रहादौ आवाहिता पूजिता और तत्रैव तस्याः विसर्जनं क्रियते। तो प्रणम्य क्षमस्व इति प्ररोच्य प्रपूजितं देवी चक्रं विसर्जयेत् इति भावः। शृणुदेवी प्रवक्ष्यामि मंत्रयोगं यथाविधि यत्रानेन विधानेन साधकेन प्रपूज्यते देशे वा नगरे ग्रामे तत्र क्षोभः प्रजायते। एवं श्रीचक्रार्चने एवं लिखितम् यत्र कुत्रापि श्रीचक्रं विधिपूर्वकं समर्च्यते तत्र क्षोभः भवति। तस्मिन् ग्रामे तस्मिन् नगरे तस्मिन् राष्ट्रे बहुक्षोभः जायते। तो तत्र क्षोभो हि नाम तत्र क्षोभः भवति कल्याणाय सर्वेषाम् उपकाराय क्षोभः भवति। तत्र क्षोभे काचित् उपद्रवादि प्रसंगः न भवति। उते तु देशिकः पश्चात् मण्डले बलिमारभेत्। प्रपञ्चसारे देशिकः यतो हि अत्र प्रपञ्चसारे अस्य दीक्षायाः प्रकरणं वर्तते। गुरुणा एव सर्वं करणीयम्। यदा शान्ति बलिं हरेत्। अच्छा किंचित प्रपंचसार अवलोक्यते बॉबी भट्टजी सन्ति किम्? जी जी स्वामीचरण। तो भगवन् प्रपंचसारस्य अग्रे किमासीत् दक्षिणामूर्ति परमेश्वरस्य और प्रासाद मंत्रस्य दक्षिणामूर्ति मंत्रस्य अस्माभिरधीतम्। अद्य किम् अध्येयम्? अघोर मंत्रस्याभिधीतम्। अघोरस्य भी जातम्। अघोर घोर घोर तनो स्फुर सुर प्रस्फुर प्रस्फुर चट घोर घोर तनुरूप चट चट प्रचट प्रचट कह कह बम बम घातय घातय हुम भट स्वाहा ये भवति अघोरम। इदानीं वर्तते मृत्युंजय मंत्रः। खसप्तमकर्णयुतोर्धचन्द्रवान् खकारम् आरभ्य सप्तमः किं भवति? खं गम घम ngम चम छम जम। खका खवर्णम् आरभ्य सप्तमः वर्णः भवति जगान। कर्णयुतः कर्ण ऊकारः अर्धचन्द्रः अनुस्वारः कुपञ्चमो बिन्दुयुतो ध्रुवादिवः। कुपञ्चमः अस्य पञ्चमः जूम् सः ककारस्य पञ्चमः।
मनुस्तयं मृत्युजयात्मकः स्फुटं समीरितः साधक रक्षण क्षमः। ये साधक रक्षण क्षमः दिवाकर जी सन्ति किं मध्ये? दिवाकर महाभागः सन्ति गता वा? अद्य नैव आगता? सन्ति गुरुदेव। अच्छा, तत्र नेत्रतन्त्रे अस्माभिरधीतं। नेत्रतन्त्रे दीक्षा रक्षामपेक्षते, दीक्षा एव रक्षा भवति। दीक्षा नाम साधकरक्षणक्रमः। तत्रैव अस्य मृत्युजितमन्त्रस्य महात्म्यं रक्षणम् आसीत्। तो रक्षणम् एव दीक्षा भवति। अस्य ये जूंसः इति मन्त्रस्य जूं बीजं सह शक्तिः, सकार कुपञ्चमः भवति, ककार कुपञ्चमः इत्यस्य अर्थः सम्यक् न स्मरति। सह शक्ति, जूं बीजं जो सह शक्ति। पठ्यतां बॉबी जी। जी हाँ। ऋचिरस्य कहो लाक्ष छंदो दिव्याधिकाच गायत्री स्याद् देवता मृत्युंजय रुद्रो अंगान्यथा तरेद भृगुणा कोटित नलिन कंसम मौलिबद्धेन्दुरेखा गलद मृत जलार्दम चंद्रवन्यर्क नेत्रन सफर कलित मुद्रा पाशवेदाक्षमालं स्फटिकर विर मुक्ता गौरी मीठन्न मामे जप कब मंत्र हाँ ठीक ठीक, पढ़ो, पठ्यतां पठ्यतां। जप्तव्यो अयम मंत्र वर्ज्य त्रिलक्षण दीक्षा पूर्वम होम कृत श्राद्ध सांसे दुग्धा जाते शुद्ध खंडे गूढ़ च्या गुर्वा देशा साधको हव्यवाहे अर्चा कार्या नित्य शाशैव पीठे श्राद्धप्यंगै लोकपाल तदस्तै सम्यक पूजा वस्तुधिर्मंत्री जापि प्रोक्तम हेत चेतन मृत्युजेतुर्विधानम्। ये कुपञ्चमः भवति, को नाम पृथिवी, पृथिव्याः बीजं बीजाक्षरं भवति लकारः, लकारम् आरभ्य पञ्चमः। अत ल व श स सविसर्गः। एवं अस्य जूं सः केषाञ्चित् मते प्रणवपूर्वकम् और प्रणवपूर्वकम् और अग्रे मां पालय पालय इत्यप्यधिकं श्रीविद्याक्रमे ओम जुं सा मां पालय पालय इति मन्त्रः वर्तते। क्वचित् ह्रस्वं वर्तते, तत्र ह्रस्वम् अस्माकं क्रमे नास्ति। यतोहि कर्णयुतो अर्धचन्द्रवान् कर्णः भवति दीर्घ ऊकारः। अत एव जूम् इति बीजं सः इति शक्तिः। जूं सः पुटितं स्फुटितं वा। अच्छा जी। तदनन्तरं जब तो योऽहं मन्त्रिवर्यस्त्रिलक्षं दीक्षापूर्वं होमकृत् स्यात् दशांश। दशांश होमः, जपः, पूजनम् अस्य मन्त्रस्य, मृत्युञ्जयमन्त्रस्य होमादिकं कुर्यात्। मृत्युञ्जयमन्त्रस्य पारमार्थिकं, पारमार्थिके अर्थे भवति यथा त्र्यम्बकम् इति मन्त्रस्य पारमार्थिके अर्थे पारमार्थिकं भवति अर्थः मृत्योर्मुक्षीय मामृतात्, अर्थात अमृतधर्मणा नित्यशुद्ध बुद्ध मुक्त स्वभावात् माम पृथक माकार्षी और माम मरणधर्मेभ्यः वियुज्य और अमृतधर्मेण स्वात्मना स्वात्मनि माम अवस्थापय इत्यस्य पारमार्थिको अर्थः। तो तद्वद् होम जुंसा इत्यस्य अपि अर्थः नेत्रतन्त्रे बहु विस्तीर्णं वर्तते। सम्पूर्ण ग्रन्थजातम् अस्यैव मन्त्रस्य उपबृंहणं वर्तते। तत् एकवारम् अस्माभिः अधीतं, पुनः कदाचित् संयोगे स्यात् पुनः पुनरवलोकनं करिष्यामः। अद्य तावता विरमामः। ओम नमो अहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभासि।
नागच्छति मौता तस्य परीक्षा संपदमस्ति संपदस्य सः परीक्षायां संपद अयो